पुलस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वज्रशव्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च अर्वाय च वैशन्ताय च वसुपतये च नमो रुद्राय च भीमाय च नमो अग्नेवलाय च द्विवदनाय च नमो हरये च हमीयजे च नमो विक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः चन्द्राय च महेश्वराय च नमः शिवाय च विवदनाय च नमः कीर्त्याय च गौर्याय च नमः पार्याय च वार्याय च नमः प्रकरणाय च उत्तरणाय च नमः दाव्याय च लास्याय च नमः कस्याय च वेद्याय च नमः श्रीदस्याय च प्रभाष्याय च प्रवत्स्याय च नमः किकौशलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गह्याय च नमः स्तल्प्याय च गेह्याय च नमः कार्त्याय च गह्वरेष्ठ्याय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च नमस्याय च वस्तुष्याय च हरित्याय च नमो लोक्याय गोलप्याय च नमः ऊर्जाय च सूर्याय च नमः पारण्याय च परदत्याय च नमो भद्रमाणाय च नमः किलने च प्रकिलने च नमो वक्किरिकेभ्यो देवानामो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्सेभ्यो नमः अनर्हतेभ्यो नमः आमीवत्सेभ्यः द्वावेन्मदस्मते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां रोमो येषां किञ्चनां याते रुद्रशिवा धनो शिवा विश्वाहेशिनी शिवा रुद्रस्य भेषजीतयानो मृतजीवसे विभागो रुद्राय तपसे कवर्तिने क्षेत्रीराय प्रभरामहे पतिं प्रधानश्चमसद्विवरेश्वरे विश्वपुष्कराय अस्मद्दनातनं प्रणानो रुद्रोतनोमयस्कृते क्षयद्वीराय नमसा विधेमते यच्छञ्चयोष्टये मान आयुषिमानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नराष्टमे तिलाष्टमे मुद्गाष्टमे खल्वाष्टमे गोधूमाष्टमे मसुराष्टमे प्रियङ्गमष्टमे नवष्टमे श्यामाकाष्टमे नीवाराष्टमे अष्टमे वनस्पतयष्टमे हिरण्यं च मे यष्टमे सीसं च मे त्रिपुष्टमे श्यामं च मे लोहं च मे अग्निश्च महावष्टमे वीरुधश्च ओषधयश्च मे कृष्णवत्स्यं च मे कृष्णवत्स्यं च मे ग्रश्च मे श्रिणो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजा च मे त्रिविश्च मे त्रिवी च मे दित्यवाच्च मे दित्यौहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौहि च मे पष्ठवाच्च मे पष्ठौहि च म उक्षा च मे वशा च मर्षभश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रै यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे षाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टादन्तु ॐ शान्तिः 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 शरदस्याय स्वाहा हरित्याय स्वाहा
चोरप्याय च स्वाहा ॐ नमो निर्मल्याय च ऊर्ध्याय च स्वाहा ॐ नमः पर्ण्याय च वर्णसज्जाय च स्वाहा ॐ नमो पग्रमाणाय च विघ्नते च स्वाहा ॐ नमः अखिलते च प्रखिलते च स्वाहा ॐ नमो वक्रिकेभ्यो देवानागुं हृदयेभ्यः स्वाहा ॐ नमो विक्षीणकेभ्यो देवानागुं हृदयेभ्यः स्वाहा ॐ नमो विचिन्वत्केभ्यो देवानागुं हृदयेभ्यः स्वाहा ॐ नमः आमीवत्केभ्यो देवानागुं ॐ मे कृष्णमशिवतमशिवो न समनाभवा परमे वृक्षायुधन्निधाय कृत्यं वसानाचरपिनागम्यप्रदागहि स्वाहा सदोषधेमावर्धन्तु वाङ्गिरः जुम्मेर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयदिश्च मे प्रसिदिश्च मे धीरिश्च मे कृतश्च मे सरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुखश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च महाधीरञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे पञ्चविगुंसतिश्च मे सप्तविगुंसतिश्च मे नवविगुंसतिश्च मे एकत्रिगुंसश्च मे त्रयस्त्रिगुंसश्च मे चतस्रश्च मे अष्टौ मे द्वादशश्च मे षोडश मे विगुंसतिश्च मे चतुर्विगुंसतिश्च मे अष्टाविगुंसतिश्च मे द्वात्रिगुंसश्च मे षट्त्रिगुंसश्च मे चत्वारिगुंसश्च मे चतुश्चत्वारिगुंसश्च मे अष्टाचत्वारिगुंसश्च मे वाजश्च प्रसवश्चाभिजश्च कृतश्च शुभश्च मूर्धा च कृष्णेश्चान्द्यायनश्चान्द्यश्च भुवनश्च भुवनश्चाधिपतिश्च स्वाहा आत्मने नमः ॐ दशपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिवाय वशतां निर्वशतात्मने गुणाय ॐ ज्योतिष्ठामात्मने नेत्रत्रयाय भूषणां सर्वदुष्टात्मने अस्ताय फला शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णं सदानन्दं सदाशिवमहं भजे सुनवामसोममराति यतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा वोश्च पृथ्वी बहुला न उर्वी भवादोकायतनया यशय्योः विश्वानि नो दुर्गः दातवेदस्सिन्धन्ननावादुरितादिवर्षि अग्ने अत्रिवन्मनसा गृणालोऽस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निं भुवेम परमार्थसस्तात् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिमीड्यो अध्वरे सुजनाच्चहो दानव्यश्च सत्सि स्वाञ्चाग्ने सर्वं विप्रे स्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टबीजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमपि पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौ दैत्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद् विराडजायत विराजो अधिपूरुषः स धातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवर्णयदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् मृदिशश्चतस्रः त्वमेवं विद्वानमृतयः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सचन्दे यत्र पूर्वे साध्याः सन्ति देवाः
प्राणस्तमे व्यानस्तमे सुष्टमे चित्तञ्जमादीतञ्जमे वाच्यमे मनस्तमे चक्षुष्टमे श्रोत्रञ्जमे दक्षस्तमे बलञ्जमोदस्तमे सहस्तमायुष्टमे धरातम आत्मातमे तनूष्टमे धर्मतमे ब्रह्मतमेऽङ्गानितमे स्थानितमे परोगुंसितमे शरीरानितमे आधिपत्यञ्जमे मन्यस्तमे भामस्तमे मस्तमे भस्तमे देवातमे महिमातमे परिमातमे प्रतिमातमे प्रसादमे द्राभुयातमे वृद्धञ्जमे वृद्धिष्टमे सत्यञ्जमे श्रद्धातमे जगच्चमे धनञ्जमे वदस्तमे प्रतिष्ठमे क्रीडातमे मोदस्तमे जातञ्जमे निश्चिमानञ्जमे वित्तञ्जमे वेद्यञ्च नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः एभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो प्रसख्यसाहिने वयं वै श्रवणाय कुर्महे स मे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणाय नमः तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परः स महेश्वरः रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् भक्त्या प्रभो स्वीकुरु छत्रं श्रीमहादेव शम्भो जय श्रीमहादेव शम्भो साम्राज्येनाभिषिञ्चामीन्द्रस्य राज्येनाभिषिञ्चामि यथा साम्राज्येनाभिषिञ्चामि